श्रीमद्भागवतं पञ्चमस्कन्धः अधविंशोऽध्यायः 28 श्लोकम् अधप्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरसाक्षात् आधुनो यद्वशे स्फुटम् एवमेव ततीमण्डोदात्भरत पुष्करद्वीपस्ततो द्विगुणयामक समन्तत उपकल्पितक समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करं ज्वलन शिखामल कनकपत्रायुधायुतं भगवत कमलास तस्यात्याशनं परिकल्पितं तद्दिवमध्ये मानसोदरनामैक एवार्वाचीन पराचीन वर्षयोगो मर्यादाचलो अयुतयो च नोच्चराय यामो यत्र तु शतस्रुषो दिक्षो चत्वारि पुराणि लोकबालानामित्रान् दीनां यदोपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमत संवत्सरात्मकं चक्रं देवानामहोरात्राभ्यां परिभ्रमति तद्वद्वीपस्याप्यतिपतिः प्रियव्रतो वीदिहोत्रो नामैस्तस्यात्मजो रमणकधात किनानामानौ वर्षपति नियुज्य स स्वयं पूर्वजवत् भगवत् कर्मशील एवास्ते तद्वर्ष पुरुष भगवन्तं ब्रह्मरूपिणं शकर्मेण कर्मणा आराधयन्ति तं चोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं च नोच्चयेत् येहान्तमद्वयं शान्तं तस्मै भगवते नमयति ऋषिरुवाच ततः परस्ताल्लोकानामाचलो लोकालोकयोरन्तराले परित्वुपक्षिप्तः यावन्मानसोत्तरमेर्वोरन्तरं धावति भूमिः काञ्चनी अन्या आदर्शथलोपमा यस्यां प्रकृतः पदार्थो न किञ्चित् पुनः प्रति उपलभ्यते तस्मात् सद्व परिकृत आसीत् लोकालोक इति समाज्ञा यदनेनाचलेन लोकालोकस्यान्तर्वर्धिनावस्थाप्यते स लोकात्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवाभवकर्णाकानां ज्योतिर्कणानां कभस्तयोर्वाचीनां त्रिलोकानां विदन्वाना न कदाचित् पराचीना भवितुमुत्सकन्ते धावदुन्न नखनायामक एधावन्लोकविन्यासो मानलक्षण संस्थाभिः विचिन्तित कविभिः स दु 50 भूकोलस्य दुरीय भाकोऽयं लोकालोकाचलक तदुपरिष्टा च सदसृष्ट्वा शास्वव आत्मयोनिन अखिल जगत् पुरुणादिनिवेशिता ये विरतपदय ऋषभग पुष्करसूडो वामनो अपराजित इति सकललोकस्थितिहेतवक तेषां स्वविभूतीनां लोकबालानां विविधवीर्योभ ब्रह्मणाय भगवन् परममहापुरुषो महाविभूतिपतिः अन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्म ज्ञान वैराग्य ऐश्वर्य अत्यष्टमहासिद्धिः उपलक्षणं विश्वक्षेणादिभिः स्वर्भाषदप्रवरैः परिवारितो निजवरायुधोप सोपितैः निजभुजदण्डैः शन्दारय मानस्तस्मिन् गिरिवरे शमन्तात् सकललोकस्वस्थयास्ते आकल्पमेवं वेषं कथ एष भगवान् आत्मयोगमायया विरचित विविधलोकयात्रा गोपिदायेद्यर्थः यो अन्तर्विस्तारयेतेन हे लोकपरिमाणं च व्याख्यातं यत् बहिर्लोकालोकाचलात् ततः परस्तात् योगेश्वरगतिकं विशुद्धाम् उदाहरन्ति।